ओम श्री महागणाधिपतये नमो नमः। ओम गणानान्त्वा गणपतिं भवामहे कविं कवीनाम् उपमष्टवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजरेवती धीनाम वित्रवतो श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम। ओम श्री महागणाधिपतये नमो नमः। अपवित्र पवित्र वा सर्वावस्थांगतो विवाश्वरेत्म एकाक्षं सबाह्याभ्यंतर सुजिः पुण्डेगाक्ष पुनरेकाक्षाय नमः। श्री महागणाधिपतये नमः। सोमस्तुवाज्ञः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, कृष्णाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षाय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो वधुसाजाः एते भूमिवारकाः एते शामिरोदेन ब्रह्मकर्मसमारभे। ओम भूः ओम भवः ओम स्वः ओम महः ओम नरः ओम दभः ओम सत्यं सर्वेण्यमृगोजस्महेदयन् हृदयाद् ओमाबोध्योतिरसोमृतं ब्रह्म बोद्भवस्वरोम् मम यजमानस्य वाक्यद्वारा श्रीब्रह्मस्वदस्य श्रीब्रह्मेश्वरप्रीत्यर्थं शुभाभ्यां शुभे सौनमुहूर्ते श्रीरामष्टराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धेश्वरः कल्पे वैवस्वतः मन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भारतवर्षे पदकण्डे मरोः दक्षिणः दिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावर्योः मध्यप्रदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरणनन्दोस्पर्धमान व्यवहारगजान्द्रवर्ण स्वस्ति श्री विश्वावसनाम संवत्सरे दक्षिणाजने हेमन्त्रोतो पौष्यमासे शुक्लपक्षे सप्तम्यां वासरः वादरस्तो शुभवासरे स्थिरवासरे सुनक्षत्रे शुभयोगे शुभकर्ण एवं गणविशेषण विशिष्टायां सुपतितो श्रीमान् गोत्रः नामधेयः। अस्यां यवानसश्रमान् ततः गोत्रो द्वस्य अस्यवानस्य नागेश्वर गोत्रो द्वस्य सन्तोषकमा नामधेयः आयुष्यापरित्यर्थो यवानस्य मनोवाञ्छिताफलसित्यर्थम् इष्टकाम्यार्थसित्यर्थो यवानस्य विवाह समये सकल प्रतिबंधकदोषनिवृत्त्यर्थं मनोवाञ्छिताफलसित्यर्थं सकल श्रेयश्चग्रहदेवता संपूर्णः अनुग्रहकटाक्षवीक्षणाफलसित्यर्थो यवानस्य सह कुटुम्बस्य सबान्धवस्य क्षेमस्थैर्यधैर्यविजय अभयायुर्गैश्वर्याभिवृत्त्यर्थं धर्मार्थकाम मोक्ष चतुर्विधवलुषार्थसित्यर्थं यज्ञकुलसर्वकार्यः सानुकूलिताफलसित्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजयसित्यर्थं यवानस्य जातकरीत्या गोचाररीत्या आदित्य नवग्रहदेवता शुभ एकास्थानसित्यर्थं श्रेयश्चग्रहदेवता संपूर्ण अनुग्रह प्रसाद द्वारा जवानस्य जातकरीत्या सकल शनेश्वरग्रह दोषनोत्यर्थं यवानस्य जातकरीत्या लग्नात् लग्नस्थानस्थित लग्नात् द्वितीयस्थानस्थित लग्नात् चतुर्थः स्थानस्थित लग्नात् अष्टमस्थानस्थित शनेश्वरग्रह दोषनोत्यर्थं शनेश्वरस्वामी देवताः संपूर्णः अनुग्रह प्रसादसित्यर्थं यवानस्य विवाह काले सकल प्रतिबंधक दोषनिवृत्त्यर्थं सकल दुष्टदोषपरिहारार्थं शनेश्वरस्वामिनः अनुग्रह प्रसादसित्यर्थं शनेश्वरस्वामिनः यथाशक्ति तैलाभिषेकन सहित यथाशक्ति हवनं करिष्ये। ओम गंगे जमने जवा कृष्णा गोदावरी सरस्वती नर्मदे जलेस्मिन् सनदं कावेरी तुंगभद्रा कृष्णवे न्याजगौतमी भागीरथी विद्याः पंचगंगा प्रकीर्तिताः यान्तु श्री शनेश्वरस्वामी देवता पूजा धूमप्रतीक्षकारकाः कलशोदकेन पूजा द्रव्याणि संप्रोक्ष्य देवो आत्मानं संप्रोक्ष्य श्री महा शनेश्वरस्वामिने नमो नमः। ततः ध्यानो ओम नीलाञ्जन समाभासमोरविपुत्रं यमाग्रसं छायामार्ताण्ड सम्बोधं तं नमामि शनेश्वरस्वामिने नमः। ध्यात्वा ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि सुवर्णरत्नखचिते हेमसिंहासनार्धं पुष्पाणिं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धाचमयं समर्पयामि शिरसि स्नपयामि स्नानो। ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवभूतो दशवे नमः नमस्ते अस्तु धर्मणे बाहुभ्यां तदे नमः यादृशवतमाशिवं भोवते दरुः शिवाद्रव्याया तवतया नोर्द्रमणया यातेर्दशवादनो रघोरापापकासने तयानस्तन भाषन्तमया अग्रशन्ताभिजागसीः यामिशङ्ग्रहन्तस्ते प्रशस्तवे शिवाङ्ग्रतदाङ्ग्रमायिकंसे पुरसञ्जगतो शिवेन वजसा त्वागरिसाच्छावदामसि यथा नः सर्वं जगत यक्ष्मकोसमनासद अध्यवोचत वक्ता प्रथमो देव्यो विशको अहेगः सर्वान् जन्मजन् सर्वाश्च यादुधान्यः असोजस्ताम्रो अरुणदुब्रश्मङ्गलः ये जयमागं रुद्राविदो दक्षसदासा श्रुतो वै शाको येडयमहे असभ्यो सर्पनीलग्रीवो विलोहितः उदयनं गोपादसन्नदसन्नदार्यः उदयनं विश्वा भूतारिष्टानुयातनः नमोऽस्तु लिग्गवायसहस्राक्षाभिषे अथोज सत्त्वानोऽहं तेभ्यो कर्णमः प्रपञ्चस्तु योरात्मयोर्ध्यां याश्च देहस्तविपराधा भगवव अवदति रस्तकोसहस्राक्षसजुते ऋषेरल्यानां मुखा शिवो नः सुमना भव विद्यन्नकवर्जनावशल्योपानपाकमुत अनेशन्नस्य शवाभरस्यङ्गतिः याते हेतर्मेडुष्टभहस्ते भववते द्रुः तयास्मान् विस्पदस्म यक्ष्मया भृपुजा नमस्ते स्तवायुधायाना तदा इष्टवे उभाभ्यां तदे नमो बाहुभ्यां तव धन्मने परदे धन्मनो हेतरस्मान् वणक्तु विश्वतः
अतो युष्टवारे स्मृतहितौ नमस्ते स्तपर्निष्पे स्वराज महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरद्राजलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेना अन्ये दिशाञ्जपदये नमो नमः वृक्षेभ्यो हरकेशेभ्यो पशूनां नमो नमः सस्पिञ्जराय त्विषेमदेवदीनां नमो नमः अब्धाय व्याधनेन्नानां पतये नमो नमः मार्गजाय विदने अष्टानां नमो नमः भवस्य हेत्यजगदां नमो नमः रुद्राय ददामि क्षेत्राणां पतये नमो नमः सुतायाहं द्यावनानां नमो नमः रोहिताय सबदेवक्षानां नमो नमः देवानयक्षानां नमो नमः भवन्तये पारवस्कदावशिदेनां नमो नमः चर्वशाय कंदे देवतीनां नमो नमः कृष्णवेदाय दावदेहस्पनां नमः नमः सहमानाय व्याधना व्याधनेनां नमो नमः कौकाशस्तेनानां नमो नमः सिंह ईश्वरपदेस्कराणां नमो नमः मंजदेव्रंजदेस्तायुनां नमो नमः शरवे प्रजायारण्यानां नमो नमः शगाव्यो जिगागमो सद्योमष्टदां नमो नमः स्मद्यो रक्तञ्जरद्यो प्रकुन्दानां नमो नमः श्रीजरे गिरिजरायकुलञ्जानां नमो नमः आयुष्मद्यो तन्भाविद्यश्च वो नमो नमः तन्मानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आयुष्यद्यो एभ्यश्च वो नमो नमः स्यद्यो विद्यद्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वद्यो जाग्रद्यश्च वो नमो नमस्तिष्ठद्यो दावद्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्यो आस्वापदेभ्यश्च वो नमः नमः भवाय च रद्धाय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कवर्धनाय च विजुक्तकेशाय नमः सहस्राक्षाय च तदन्वने च नमो गरिसाय विष्टाय च नमो वरिष्ठमाय च नमो ह्रस्वाय च वनाय च नमो वरदाय च वर्षीय च नमो अर्ध्वाय च वृद्धनाय च नमो गृहाय च प्रथमाय च नमो आजवे च धीराय च नमः शीघ्रियाय च दशेभ्याय नमो ऊर्म्याय च वस्वन्याय नमः स्रोतस्याय दद्येभ्याय च नमो ज्येष्ठाय च करश्चाय च कल्पपूर्वजाय च प्रजाय च नमो देवाय च कल्पाय च नमो जगन्याय च बुद्ध्याय च सोभ्याय च रुसाय च नमो याम्याय च क्षेम्याय च नमः वरवर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च मोमन्याय च कक्षाय च नमः श्रवाय च प्रतिष्ठवाय च नमः आयुषेराय च चातुराय च नमः स्वराय च वन्दे च नमः ब्रह्मणाय च वरोधनाय च नमः ब्रह्मणाय च कवचनाय च नमः सुताय च जोसदेराय च दुब्जाय च हरण्याय च पुष्टाय च प्रदाय च उदाय च प्रहिताय च नमो ऋषिंगनाय च शतसेक्ष्णाय च वैजाय च नमः स्वायुधाय च स्वधन्वनाय च नमः सत्याय च वत्थाय च नमः काठ्याय च नीप्याय च नमः सुदाय च नमः च वन्दरं गोप्याय च वटशाय च मोमशाय च परशाय च नमः मेघ्याय च विद्युताय च मित्राय च नमः रेश्माय नमः वास्तव्याय च वास्तवाय च हर ओम हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतय च नमः उग्राय विमाय च नमः गृहवदाय च दुरवदाय च नमः मन्त्राय च हनयसे च नमः क्षेभ्यः हरकेशेभ्यो नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवताराय च ओम शान्ति शान्ति शान्तिः आपोष्टावयवस्थानवूर्धे तदा नमः हिरणाक्षतयोपसतवर्तत्वस्य भाजरः उषधिनो मातः स्मारकमावहाय शिक्षा यर्नदा आपो जन यथा जनः ओम श्री परमेश्वर महाधनेश्वर स्वामी नमः वामदेवाय नमः स्नानरूपयामि ज्येष्ठाय नमः अभिवस्त्रास्मरान्निषादनो स्तुगा पूजमानाः रविन्द्रावर्तमेनोरण्याभिस्तादनो देवसमा ज्येष्ठाय नमः वस्त्रान्तरयामि श्रेष्ठाय नमः यज्ञापि वेदं परं मन्त्रमजवदेर्यस्संप्रस्ताद्वैश्वभ्यं प्रथमसुब्रह्मयज्ञा वेदं सह श्रेष्ठाय नमः वेदान्तरयामि कालाय नमः गन्धद्वारान्तरादिशां तुष्टां ग्रहेम् ईश्वरीं सर्वदानां तां पयस्रीं तिसृजनादञ्जनान्तरयामि आयते पराजने दूर्वारोहं दुष्पणीहृदाश्च वन्दे गानि सप्तस्य ग्रामेश्वैः पूजां समर्पयामि ओम शनेश्वरस्वामिने नमो नमः ओम शनाजय नमः ओम शनेश्वराय नमः ओम शान्ताय नमः ओम सर्वाभीष्टवरप्रदायिन्ये नमः ओम शरण्याय नमः ओम वरेण्याय नमः ओम सर्वेशाय नमः ओम सौम्याय नमः ओम सुरवन्ध्याय नमः ओम सौरवन्ध्याय नमः ओम सुरलोकविहारिणे नमः ओम ओम सकाशमस्पष्टस्थाय नमः ओम सुन्दराय नमः ओम घनाय नमः ओम घनरूपाय नमः ओम गानाभरणधरणे नमः ओम गणासार विलेपाय नमः ओम गजोदयाय नमः ओम मंदाय नमः ओम मंदज्येष्ठाय नमः ओम महनीय गुणात्मने नमः ओम मार्त्या पावन पादाय नमः ओम महेश्वराय नमः ओम छायापुत्राय नमः ओम सर्वाय नमः ओम सदा सरदूर्णारवधारणाय नमः ओम जर स्थिरस्वभावाय नमः ओम जरस्थिरस्वभावाय नमः ओम जसलाय नमः ओम नीलवर्णाय नमः ओम नित्याय नमः ओम नीलाञ्जनविभाय नमः ओम नीलाम्बर विभूषणाय नमः ओम निश्चलाय नमः ओम वेद्याय नमः ओम विधिरूपाय नमः ओम विरोधाधार भूमाय नमः ओम भेदास्पदस्वभावाय नमः ओम वज्रेहाय नमः ओम वैराग्यदाय नमः ओम वीराय नमः ओम वेदरोगभयादाय नमः ओम विभावोम विवत्वंसर परेशाय नमः ओम विद्वंसाय नमः ओम विस्वन्द्याय नमः ओम कृतज्ञाराय नमः गुणाय नमः ओम कूर्मांगाय नमः ओम कुत्सिरूपाय नमः ओम गौरांग नमः गुरुनिवने नमः ओम कुत्सिताय नमः ओम गुणाढ्याय नमः गुणाढ्याय नमः गोचाराय नमः ओम अविद्यामोरणासनाय नमः विद्याविद्यस्वरूपिणाय नमः ओम आश्यकारणाय नमः ओम आवद्धृणते नमः ओम वैष्णवभक्ताय नमः ओम वसने नमः ओम विविधागम वेदिने नमः ओम विधिस्तुत्याय नमः ओम ध्याय नमः विरूपाक्षाय नमः वरेष्ठाय नमः ओम वरेष्ठाय नमः ओम गरेष्ठाय नमः भुजाङ्कृताय नमः वरदाभयहस्ताय नमः ओम मानाय नमः ओम ज्येष्ठापत्नी समेताय नमः ओम श्रेष्ठाय नमः ओम मितभाषणे नमः ओम कष्टोघ्न सकराय नमः ओम दुष्टिदाय नमः ओम सत्याय नमः ओम स्रोतगम्याय नमः ओम भक्तस्याय नमः ओम
భానవే నమః ఓం భానుపుత్రాయ నమః ఓం భవ్యాయ నమః ఓం భావనాయ నమః ఓం ధర్మమండలస్థంస్థాయ నమః ఓం దానదాయ నమః ఓం ధనదాయ నమః ఓం ధనుష్పదే నమః ఓం తరో ప్రకాశదేహాయ నమః ఓం సామసాయ నమః ఓం విశేష जनवन्ध्याय नमः ओं विशेषवरदाय नमः ओं वसीकृत जनने नमः ओं वसूनाम्बते नमः ओं केशराय नमः ओं केकराय नमः ओं केकसाय नमः ओं ककेसाय नमः ओं नीला ओं घनैलाम्बराय नमः ओं कठिन्याय नमः ओं कन्यमानसाय नमः ओं आत्यगणस्तुत्याय नमः ओं निश्चलाय नमः ओं नित्याय नमः ओं निर्गुणाय नमः ओं गुणात्मने नमः ओं निरामयाय नमः ओं नित्याय नमः ओं नित्याय नमः ओं वन्दनाय नमः ओं धीराय नमः ओं देव्याय नमः ओं दीनार्तिहरणाय नमः ओं दैन्यनाशकराय नमः ओं आर्तजाय ओं आर्याजनगण्याय नमः ओं क्रोराय नमः ओं क्रोरज्येष्ठाय नमः ओं ग्रामगोदकराय नमः ओं कलात्रपुत्र शत्रुत्वकारणाय नमः ओं परिपोषिता वक्ताय नमः ओं परभीतिहराय नमः ओं भक्तसङ्घ मनोभीष्टवरदाय नमः ओं श्रेष्ठस्वामी नमः ओं नानाविधपरिवनान्तरष्पाक्षतनमस्काराणि समर्पयामि नमस्करोमि परमरः धूपं वनस्पतिवरदिवे नानागन्धे संयुतः श्रवानां धूपोऽयं प्रतिगृहीतां श्रेष्ठस्वामी नमः धूपं प्रकल्पयामि साक्षात् प्रत्यक्षः देवन्द्रसयामि धूपदीपानन्तरं शुद्धाचमयं समर्पया नैवेद्यं ददाति ओं भूर्भुवस्वः तत्सर्वण्यमर्गोऽस्मिः धियोयानः प्रचोदयात् सत्यं वर्तेन परशञ्चयामि शनेश्वरस्वामिने नमो नमः यदा वागानवसराद्धुं नारिकेलसहित मधुरफलानि ददामि ओं प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये वाणीं समर्पयामि अमृताभिधानमसि उत्तरा उपासनं समर्पयामि सक्षलामदक्षलमके शुद्धा आत्मयं समर्पयामि भूगले सकर्पूरेणागवलेदले मुक्ता नमाय कुन्दाम्बूलं प्रदेवरजितां शनेश्वरस्वामिने नमः ताम्बूलार्ध इति पुष्पाणि समर्पयामि पुष्पाक्षतां समर्पयामि अघोरेभ्यः यदि नीराजनं दर्शयामि ओं अघोरेभ्यो घोरेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यः सर्ववर्वेभ्यो नमस्ते स्त्रोद्रोपेभ्यः सम्राजं जवराज्ञवेष्टिराजमग्रहे लक्ष्मीराष्टस्यामुखे दयामासकं सुजामसि सन्ततः श्रीरस्तु समस्तषण्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यषण्मङ्गलानि भवन्तु शनेश्वरस्वामी नमः आनन्दकल्पमङ्गल नीराजनन्दरस्यामि नीराजनानन्तरं शुद्धा आतमयं समर्पयामि नमः पार्वतीपतये हर हर महादेव हर शम्भो शङ्कर शनेश्वरस्वामिने नमो नमः ओं अतः मन्त्रपुष्पम् ओं परमेश्वराय नमः ओं राजाधिराजाय प्रसय साहिने नमो वयं वै श्रवणायुर्महे समे कामान् कामकामाय वश्यो कामेश्वरो वै श्रवणो दातो कुबेराय वै श्रवणाय महाराजाय नमः ओं वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं प्रो नमः तत्सर्वभूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः त्वं तदावापो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सर्वम् ईशान सर्वध्यानाम् ईश्वर सर्वोदानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्ताण्ड सम्बोधं तं नमामि शनेश्वरस्वामिने नमो नमः तव पादारन्द्योः वेदोक्तसवर्णदीवं पुष्पं समर्पयामि भावनया प्रदक्षिणीकृता नमस्कारान् समर्पयामि चित्रमाच्छादयामि जामरां विजयामृतं गीतं श्रावयामि गजानारोहयामि स्वानारोहयामि समस्त्राजोपचार शक्योपचार भक्त्योपचार मन्त्रोपचार वेदोपचार शास्त्रोपचार सर्वोपचार पूजानि समर्पयामि यस्य मुक्त्याद् नामोख्यादवः पूजाक्रियादिभ्यो न्यूनसम्पूर्णतां जाति सद्यो वन्दे नमच्युतं त्रहीनं ग्राहीनं भक्तिहीनं परमेश्वरासनेश्वर यत्पूजितं मया देवा परिपूर्णं ततस्ते अनया ध्यानावाहनादि षोडशोपचार पूजा च भवान् सर्वात्मकः सर्वं श्रीशनेश्वरस्वामिदेवता सुप्रीताः सुप्रसन्ना वरदा भवन्तु यत्प्रौ श्रीपरमेश्वरार्पणमस्तु तत्सत् ब्रह्मार्पणम् अस्तु ఓం నమః శివాయ ఈరోజు పుష్యమాసం శుక్లపక్షం సప్తమి శనివారం పురస్కరించుకొని వేదిక్ వారధి వారి ఆధ్వర్యంలో నిర్వహించిన శనీశ్వర తైలాభిషేకంలో పాల్గొన్న ప్రతి ఒక్కరు కూడా ఆ యొక్క శనీశ్వరుని అనుగ్రహణ వారి యొక్క జాతకంలో ఉండే సకల శని దోషాలు తొలగిపోవాలని అలాగే వారి జాతకంలో నుండి ఎలాంటి శని దోషాలు అలాగే సకల రుణబాధల నుంచి విముక్తి పొందాలని కోరుకుంటూ స్వస్తి స్వస్తి ప్రజాభ్య పరిపాలయంతా న్యాయేన మార్గేణ మహిం మహేషాః గోబ్రాహ్మణేభ్యः శుభం నిత్యం లోకాः సమస్తాः సుఖినో భవంతు స్వస్తి.